शिवः शक्त्याजुकुतो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयं संपांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् बहत्येनं सौरी कथमपि सहस्रेण शिरसां हरः संक्षुभ्येनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दष्ट्रा मुररिपुपराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगण स्वमेका नैवासि प्रकटितपराभित्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वं नत्वा रतिनयनलैहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा मपाङ्गत्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणन् पाशं शृणिमपि दधाना करतलैः पुरस्तादस्तङ्नः पुरमथितुराहो पुरुषिका सुधासिन्धुर्मध्ये सुरविटपि बाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वं धन्याः कतिचन चिदानन्दलहरीम् महिं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसि सुधाधारासारैश्चरणजुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ती पुनरपि रसाम्नाय महसा अवाप्य स्वां भूमिं भुजगनिभमध्युष्टबलयं स्वमात्मानं कृत्वा स्वपिसि कुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवजुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूढप्रकृतिभिः त्रयश्चत्वारिंशत् वसुदलकलाब्जत्रिवलय त्रिरेखाभिः सार्धं तव भवनकोणः परिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः जदालोकौत्सुक्यादमरललना जन्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरं वर्षीयंसं नयनविरसं नर्मसुजडं तवापङ्गालोके पतितमनुधावन्ति सतसः गळद्वेणीबन्धा कुचकळशविस्रस्तसिचया हठात्तृट्यतकञ्चो विगलितदुकूला जुवतयः खितो षट्पञ्चाशद्विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिभिः द्विषट्त्रिंशन् मनसि च चतुःषष्टिरितिजे मयूखास्तेषामप्युपरि तव पादम्बुजजुगम् शरज्योत्स्ना शुभ्रां शशिजुतजटाजूटमुकुटां वरत्रासत्राणस्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतं सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा भणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते जे सन्तः कतिचिदरुणामेव भवतिं विरञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्भगभीर्विदधति सतं रञ्जनममी
सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः अर्वशिन्यद्याभिस्त्वां सहजननि सञ्चिन्तयति जः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः अर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः अर्दिवं सर्वामुर्वी मरुणिमनिमग्नं स्मरति च भवन्त्यस्यत्रस्यद्वनहरिणशालीननयना सहोरवस्या कति कति न गिर्वाणगणिका मुखं बिन्दुं कृत्वा कुचजुगमधस्तस्य तदधो हरार्धं ध्यायेद्जो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनजुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदित्वा माधत्ते हिमकरशिलामूर्तिमिव जः ससर्पाणं दर्पं समयति शकुन्ताधिप इव ज्वरप्लुष्टं दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्मिं तपन शशि वैश्वानरमयीं निषण्णं षण्णामप्युपरि कमलानं तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति जः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमुकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् जदेतत् तद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटां जगत्सूते धाता हरिरवति रुद्रः क्षपयति तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव स्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा तव चरणयोर्जाभिरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते सस्वन्मुकुलितकरोत्तंसमकुटा विरिञ्चिः पञ्चत्वं व्रजति हरिरप्नोति विरतिं विना सङ्कीनाशो भजति धनदो जातिनिधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचनं गतिः प्रादक्षिण्यक्रमणमसनद्याहुतिविधि प्रणामः संवेशः सुखमखिलमत्मर्पणदृशा सपर्यापर्यायस्तव भवतु जन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरणिं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः कराळं जतक्षेळं कवळितवतः कालकलना न शम्भोस्तन्मूलं जननि तव ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटवभिद कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभमुपजातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्यं नित्ये त्वामहमिति सदा भावयति जः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवरतग्निर्विरचयति नीराजनविधिम् चतुःषष्ट्या तन्त्रैः सकलमतिसन्धाय भवनं स्थितस्तत्तत् सिद्धिप्रसवपरतन्त्रैः पशुपति पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथरविः शीतकिरण स्मरो हंसः शक्रस्तदनु च परामारहरयः अमीरुल्लेखाभिस्त्रिसृभिरवसानेषु घटिता भजन्ते वर्णस्ते तव जननि नामाभयवताम्
स्मरं जोनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वं चिन्तामणिगुणनिबद्धक्षवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतै शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहजुगं तवात्मानं मन्ये भगवति भवात्मानमनघम् अतः शेषः शेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायं न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवजुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपन शशिकोटिद्वितिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परिचिता जमाराद्धुं भक्त्या रविशशिशुचीनाम विषये निरालोके लोको निवसति हि भालोकभवने विशुद्धौ ते शुद्ध स्फटिक विशदं व्योमसदृशं शिवं सेवे देवीमपि शिवसमानव्यसनिनीम् जयोः कान्त्या जन्त्या शशिकिरणसारूप्य सरणिं विधूतन्तर्ध्वन्ता विलसति चकोरीव जगति समुन्मीळत संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतं मानसचरं जदाळापादष्टादशगुणितविद्या परिणति समादत्ते दोषाद्गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय नियतं तमीडे संवर्तं जननि जननीं तां च समयां जदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राजा दृष्टिः शिशिरमुपचारं रचयति तडिद्बन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणध्येन्द्रधनुषं तमः श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतपतं त्रिभुवनं तवाधारे मूले सह समयया लास्यपरया शिवात्मानं वन्दे नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया स्वनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यैक्यं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयतु कः समीपे जच्छायाच्छुरितकिरणं चन्द्रसकलं धनुः सौनासीरं किमिदमिति बध्नाति धिषणाम् धुनोतुद्भन्तं न स्तुलितदलितेन्दीवरदलं घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बं तव शिवे जदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनबाटी विटपिनाम् वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर विषाङ्वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणं तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणी अराळैश्वाभाव्या दळिकलभसश्रीभिरळकै परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरेजस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहन चक्षुर्मधुलिह ललाटं लावण्यद्वितिविमलमाभाति तव जत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिथ सुधाले पश्यूति परिणमतिराका हिमकरः भुवौ भुग्ने किञ्चित् भुवन भयभङ्गव्यसनिनि त्वदीये नेत्राभ्यं मधुकररुचिभ्यं धृतगुणः भुवौ भुग्ने किञ्चित् भुवन भयभङ्गव्यसनिनि त्वदीये नेत्राभ्यं मधुकररुचिभ्यं धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढन्तरमिदम् अहः सूते सव्यं तव नयनमर्कात्मकतया त्रिजामं वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमम्बुजरुचि समाधत्ते सन्ध्यं दिवसनिशयोरन्तरचरिम्
विशाला कल्याणी स्फुटरुचिरजोध्या कुवलै कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णजुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला वसूया संसर्गा दळिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराङ्भेत्तुश्चित्ते प्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्ट स्मररसविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः सोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं जाति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषस्तव दृशः तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषः सफरिका इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटज्य प्रविशति दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा दवीयं सन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने बाहर्मे वा समकर निपातो हिमकरः अराळं ते पाळी जुगलमगराजन्यतनये न केशामाधत्ते कुसुमसरको दण्डकुतुकम् तिरश्चीनो जत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोग प्रतिफलितताटङ्कजुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं जमारुह्यद्रुह्यत्यवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सुकृतिरमृतलहरी कौशलहरी पिबन्त्याः सर्वाणि श्रवणचुळुकाभ्यामविरतं चमत्कारश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशस्तुहिनगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहन्नन्तर्मुकुता शिशिरतरनिःश्वासघटिता समृद्ध्याजस्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रकतायास्तव सुदति दन्तच्छदरुचे अर्बराकी सादृश्यं जनयतु कथं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनलाभादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कळया स्मितज्योत्स्नाजालं तव बदनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरी मम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशङ्काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा विजयते जदग्रासीनाया स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा
रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः अरनिवृत्तैश्चण्डांस त्रिपुरहर निर्मल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकला विलीयन्ते मातस्तव वदनताम्बूलकवला विपञ्च्या गायन्ती विविधमवदानं पशुपते स्वयारवधे वक्तुं चलितशिरसा साधुवचनैः तदीयैर्माधुर्यैरपलपिततन्त्रीं कळरवां निजां वीणां वाणी निचूलयति चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमस्तव चिबुकमौपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनाळश्रियमियं स्वतः श्वेताकाळा गुरुबहळजम्बाळमणिना मृणालीलालित्यं वहति जदहो हारलतिका गळे रेखस्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रमथमथनादन्धकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद् वा सम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललक्षारुणदलम् समं देवि स्कन्दद्विपवदनपीतं स्तनजुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं जदालोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजा वमृतरसमाणिक्यकलशौ न सन्देहास्पन्दो नगपतिपताके मनसिनः पिबन्तौ तौ जस्मादविदितवधूसङ्गमरसौ कुमारावद्यापि द्विरदवदनक्रौञ्चदळनौ वहत्यम्बस्तम्बे रमदनुजकुम्भप्रसृतिभिः समारवधं मुक्ता मणिभिरमलङ्हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तः सवलितां प्रतापव्यामिश्रां पुरविजयिनः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वत इव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव जत् कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वाला बलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसीकृतझम्पो मनसिजः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तं जानीते जननि तव रोमा बलिरिति जदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव तद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गावरतस्तनमुकुडलोमा बलिलता कलाबालं कुण्डं कुसुमसरतेजो हुतभुजः रतिर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानं विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नाभौ बलिषु च तनैतृत्यत इव चिरन्ते मध्यस्य त्रुटितटतिनीतीरतरुणा समावस्थस्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यः स्विद्यद्घटघटितकूर्पासभिदुरौ कसन्तौ दोर्मूलं कनककलशाभौ कलयता तव त्रातुं भङ्गादळमिति बलग्नं तनुभुवा त्रिधा बद्धं देवी त्रिवळिलवली वल्लिविरिव
गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बादच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषं वसुमतिं नितम्बप्रगभारः स्थगयति लघुत्वं नयति च करीन्द्राणं शुण्डा कनककदळी कण्डपटळी मुभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमपि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाणमकृत जदग्रे दृश्यन्ते दशसरफलाः पादजुगळी नखाग्रच्छदमानः सुरमकुटसाणैकनिशिता श्रुतीनां मूर्धानो तदति तव जौ शेखरतया ममाप्येतौ माता शिरसि दयया धेहि चरणौ जयोः पाद्यं पाथः पशुपतिजटाजूटतटिनी जयोर्लक्षा लक्ष्मीररुणहरचूडामणिरुचि नमो बाकं ब्रूमो नयनरमणीयाय पदयो स्तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकबते असूयत्यत्यन्तं जदभिहननाय स्पृहयते पशूनामीशान प्रमदबनकङ्केळितरवे मृषा कृत्वा गोत्र स्खलनमथ वैलक्ष्यनमितं ललाटे भरतारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुळाकोटिक्वाणैः किळकिळितमीशानरिपुणा हिमानी हन्तव्यं हिमगिरितटाक्रान्तरुचिरौ निशायां निद्राणं निशिचरमभागे च विशदौ परं लक्ष्मीपत्रं श्रियमतिसृजन्तौ शमयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कान्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकरपरतुलां कथं बाहुभ्यामुपजमनकाले पुरभिदा तदादायन्यस्तं दृशदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः स्तरूणां दिव्यानां हसतैव ते चण्डीचरणौ फलानि स्वस्थेभ्यः किशळयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमासानुसदृशी ममन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवकसुभगे जातु चरणे निमज्जन्मज्जीवः करणचरणैः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनस श्चरन्तस्ते खेळं भवनकळहंसा न जहति स्वविक्षेपे शिक्षां शुभगमणिमञ्जीररणित स्थलादाचक्षाणं चरणकमलं चारुचरितम् गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर शिवा शिवः स्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानं भासां प्रतिफलनलाभारुणतया शरीरी शृङ्गारा रसैव दृशां दुग्धिकुतुकम् औराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभागात्रे दृशदिव कठोरा कुचतटे भृशं तन्वी मध्ये पृथुरपि वरारोह विषये जगद्रातुं शम्भोर्जयति करुणा काचिदरुणा समानीतः पद्भ्यां मणिमुकुरतामम्बरमणि अर्भयादास्यादन्तः स्तिमितकिरणश्रेणिमसृणः दधाति त्वद्वक्त्रप्रतिफलनमस्रन्तविकचं निरातङ्कं चन्द्रान् निजहृदयपङ्केरुहमिव कळङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निवीडितम् अतस्तद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निवीडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयो सपर्जामर्यादा तरलकरणानाम सुलभा तथा ह्येते नीता शतमखमुखा सिद्धिमतुलां तबद्वारोपन्तस्थितिभिरणिमद्याभिरमरा
कळत्रं वैधत्रं कति कति भजन्ते न कवय श्रियो देव्याः को वा न भवति पतिः कैरपि धनै महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्ग कुरुबकतरोरप्यसुलभ गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीयाकाशित्वं दुरधिगमनिश्चीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी समुद्भूतस्थूलस्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पा कतिचन कदम्बद्भिति वपुः हरस्य त्वद्भ्रान्तिं मनसि जनयामास मदनो भवत्याजे भक्ता परिणतिरमीषामियमुमे कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलं प्रकृत्या मूकानामपि च कविताकारणतया जदा दत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकर परानन्दाभिक्षं रसयति रसं त्वद्भजनवान् निधे नित्यस्मेरे निरवधिगुणे नीतिनिपुणे निराघाटज्ञाने नियमपरिचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमन्तस्तुतपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमां प्रदीपज्वालाभिर्दिवसकरनीराजनविधि सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सकलनिधिसौहित्यकरणं त्वदीयाभिर्पग्भिस्तव जननि पाचं स्तुतिरियम् मञ्जीरशोभिचरणं बलिशोभिमध्यं हाराभिरामकुचमम्बुरुहायताक्षं लीलात्मकं हिममहीधरकन्यकाक्षं ज्ञानप्रदीपमिममीश्वरदीपदीप्तं ज्ञानप्रदीपमिममीश्वरदीपदीप्तम् इति श्रीदेव्यर्पणमस्तु।